नां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनशृण्वन्नोतिभिसीदसादनं प्रणो देवी सरस्वती वार्जेभिर्वार्जिनीवती धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ॐ। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यमाख्यभिर्यतराः स्थिरैरङ्गै तुष्ट्वा गमसस्त्वनोभिः वशेम देवहितं यदायो। ॐ स्वस्ति न इन्द्रो वृधशर्वाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु। ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृतुजं होतारं रत्नधातमः।